Ladies and gentlemen, direct your attention to the back door for the entrance of your groomsmen. Ladies and gentlemen, a round of applause for your groomsmen this morning. Ladies and gentlemen, the parents of the bride. And now, ladies and gentlemen, your groom with his parents, Mama and Mommy.
Ladies and gentlemen, a round of applause for your groom this morning. गणानान्त्वा गणपतिगं हवामहे कविं कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान् शृण्वन्नोतिभिः सीदसादनं श्रीमहागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अर्चत प्रार्चत प्रियमेधासो अर्चत अर्चन्तपुत्रका उत पुरन्न धृष्ण्वर्चत अर्चत प्रार्चत नोरीरिषोमापरादाः येन सपत्ना अपते भवन्विन्द्राग्निभ्याम् अपबाधामहेतान् वसवो रुद्रा आदित्या पुरुष्पृशम् उग्रं चेत्तारमधिराजमक्रन् दीप्यस्वजातवेद पघ्नं निरुतिं मम पशुकुष्ठमह्यमावह जीवनं च दिशो दिशा। ॐ याः फलिनीर्या फलापुष्पायाश्च बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं तस्मात् शिवम् एष्यात् अतः शान्तिं प्रयच्छ मे फलदानसम्पूर्णसकलफलावाप्तिरस्तु अयं मुहूर्तः शुभमुहूर्तो अस्तु। ॐ अर्चत प्रार्चत प्रियमेधासो अर्चत अर्चन्तु पुत्रका उत पुरन्न धृष्ण्वर्चत अर्चत प्रार्चत अद्वै ब्रह्मचारण प्राणमत्यप्रक्ष्यः मूर्धा देव्यपतिष्यत् अहमुदाचार्यश्रेयान् भविष्यामि। Hi everyone, welcome to the wedding ceremony. Here we are doing two traditionals here. So just follow, we are doing like Kerala and Gujarati mixing, okay? Don't misunderstand anything, okay? So both traditions we are doing it, okay? First we are starting with Ganesh Puja, with Ketan and Vanisa's parents. Om Gananantva Ganapatikum Havamahe Kavin Kavinam Upamashravastamam ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान् शृण्वन्नोतिभिः सीदसादनम् अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः। श्रीमहागणाधिपतये नमः। हस्तं प्रक्षाल्य आचम्य आचम्या ओम केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविंदाय नमः गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः मणिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अधोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीकृष्णपरब्रह्मणे नमो नमः। यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला आदेवी सर्वमङ्गला तयोः तुस्पृणात् पुंसां सर्वतो जयमङ्गलं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तु ते। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः शचीवृन्दराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः सीतारामाभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः मातृभ्यो पितृभ्यो सद्गुरेभ्यो नमो नमः। यं मुहूर्तः शुभमुहूर्तो अस्तु।
ಶ್ರೀ ಮಹಾಗಣಾಧಿಪತಯೇ ನಮಃ. ಪ್ರಾಣಾನಾಯಮ್ಯ. Take a deep breath. उमाभोज्य तीरसमृतं ब्रह्मभूर्भुवस्सवरं श्री परमेशमुद्दिश्य परमेश्वर प्रीत्यर्थं. परमेशमुद्दिश्य परमेश्वर प्रीत्यर्थं श्री महाजम्भोराज्ञे वर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वता मन्वन्तरे कलियुगे प्रथमपादे क्रौञ्चद्वीपे रमणकवर्षे इन्द्रवखण्डे उत्तरमेरिकायां मिसिसिपी मिसौरी महानदीनां तीरे इलिनाय राज्ये अद्य कल्याणमण्डपे अस्मिन् वर्तमानव्यावहारिकप्रभवादिषष्ट्याः संवत्सराणां मध्यिदानीं श्रीक्रोधिनाम संवत्सरे दक्षिणायने वर्षऋतौ श्रावणमासे अद्य शुक्लपक्षे त्रयोदश्यां शुभतिथौ वासरः वासरस्तु स्थिरवादरे शुभवादरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुण विशेषणविशिष्टायाम् अस्यां वर्तमानायां शुभतिथौ श्री परमेशमुद्दिश्य परमेश्वर प्रीत्यर्थं शुभगोत्रोद्भवस्य केतन्नामधेयस्य यजमानस्य अद्य पाणिग्रहणाङ्गत्वेन श्रीमान् नक्षत्रे धनुर्राशोदस्य धनुर्राशोजातस्य कुमार्याः विनिसानाम्याः उत्तराषाढा नक्षत्रे धनुर्राशोजातायाः यजमानस्य दीर्घायुष्यावुद्यर्थं सकलसौभाग्यता सिद्ध्यर्थम् अद्य विवाहमहोत्सवाङ्गत्वेन मम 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 रिपीट कुमार्याः अद्य कन्यादान अंगत्वेन आदौ गणपति अनुग्रह सिद्ध्यर्थम आदौ गणपति पूजां शुद्धि पुण्याः वाचनं वर लक्ष्मीनारायण स्वरूपाय वरपूजाञ्च अद्य करिष्ये. You repeat. मम पाणिग्रहण अंगत्वेन आदौ मम श्री महागणपति अनुग्रह सिद्धि अर्थम गणपति पूजाञ्च शुद्धि पुण्याः वाचन आख्यम कर्म करिष्ये. पुण्याः वाचनाख्यं कर्म करिष्ये. ओम असुनीते पुनरस्माचु प्राणमिहनोधेः भोगं दुःखस्येम सूर्यप्रचमलयान स्वस्त्यमृतं वै प्राणामृतमापः प्राणानेव यथा स्थानमुपह्वयते. श्रीमहागणाधिपतये नमो नमः. वक्रतुंड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव मम सर्वकार्येषु सर्वदा. श्री महागणाधिपतये नमः. ध्यायामि आवाहयामि सिंहासनं समर्पयामि. श्री महागणाधिपतये नमो नमः. पादयोः पाद्यं समर्पयामि. हस्तयोः अर्घ्यं समर्पयामि. मुखे शुद्धाचमनीयं समर्पयामि. महागणाधिपतये नमः. स्नानं समर्पयामि. गणाधिपतये नमः. स्नानानन्तरे शुद्धाचमनीयं समर्पयामि. श्री महागणाधिपतये नमः. वस्त्र उपवस्त्रार्थे पुष्पाणि समर्पयामि. अलंकरणार्थे हरिद्रादि मंगलचूर्णं समर्पयामि. कुंकुमादि मंगलद्रव्यं समर्पयामि. सिन्दूरादि मंगलद्रव्यं समर्पयामि. श्री महागणाधिपतये नमः. ओम सुमुखाय नमः. ओम एकदंताय नमः. ओम कपिलाय नमः. ओम गजकन्निकाय नमः. ओम लंबोदराय नमः. ओम विकटाय नमः. ओम विघ्नराजाय नमः. ओम विनायकाय नमः. ओम धूमकेतवे नमः. ओम गणाध्यक्षाय नमः. ओम फालचंद्राय नमः. ओम गजाननाय नमः. ओम वक्रतुंडाय नमः. ओम शूर्पकर्णाय नमः. ओम हेरंबाय नमः. ओम स्कंदपूर्वजाय नमः. ओम सर्वसिद्धिप्रदायकाय नमः. ओम श्री महागणाधिपतये नमः. षोडशनामानि पुष्पाक्षतपूजां समर्पयामि. वनस्पत्युद्भवैर्दिव्यैः नानागन्धैः सुसंयुतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्.
श्रीमहागणाधिपतये नमः धूपमाघ्रापयामि वनस्पत्युद्भवेर्दिव्यैः नानागन्धैः सुसंयुतः आघ्रेयः सर्वदेवानाम् इधर से from left hand right hand touch करो left hand से right hand touch करो this one hold in right hand that's it yeah show like this show to the Ganesha yep गणपतये नमः धूपमाघ्रापयामि श्रीमहागणपतये नमः प्रत्यक्षमङ्गलदीपं दर्शयामि धूपदीपानन्तरे शुद्धाचमनीं समर्पयामि श्रीमहागणाधिपतये नमः भूर्भुवस्सुवाः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् महागणपतये नमः अमृतफलानि निवेदयामि अमृतमस्तु ॐ प्राणाय स्वाहा अपानाय स्वाहा ॐ यानाय स्वाहा ॐ उदानाय स्वाहा तमानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये पानतर्पयामि स्वभक्षालयामि पदभक्षालयामि शुद्धाचमनीं समर्पयामि पूगीफलैः सकर्पूरैर्नागवल्लीदलैर्युतं मुक्ताचूर्णमायुक्तं ताम्बूलं प्रतिगृह्यतां श्रीमहागणाधिपतये नमः सदक्षिणाकं सताम्बूलं समर्पयामि श्रीमहागणाधिपतये नमः धाता धातॄणां भुवनस्य स्पतिर्देवगुं सवितारमभिमातिशाहम् इमं यज्ञमश्विनोभा बृहस्पतिर्देवाः पान्तु यजमानं यर्थात् श्रीमहागणाधिपतये नमः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुरम्बोदराय एकदन्ताय विघ्नविनाशिने शुभजुताय श्रीवरदमूर्तये नमः शो लाइक दिस गणपतये नमः कर्पूरनीराजनं दर्शयामि नीराजनानन्तरे शुद्धाचमनीं समर्पयामि रक्षरक्षान् धारयामि देवगुं सवितारमभिमातिशाहम् यमं यज्ञमश्विनो भा बृहस्पतिर्देवाः पान्तु यजमानं यथात् श्रीमहागणाधिपतये नमः वेदोक्त सुमुखश्चैकदन्तश्च कपिलो गजकन्निकः लम्बोदरश्च गुणोऽक्षराजो विनायकः धूमकेतर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डदुर्भकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नः मम न जायते गणाधिपतये नमो नमः मंत्रपुष्पाणि आत्मप्रदक्षिण प्रार्थना नमस्काराणि समर्पयामि गणपतये नमः मंत्रपुष्पादमुस्वपचारान् समर्पयामि चित्रमाच्छादयामि चामराभ्यां वीरयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकानारोहयामि अश्वानारोहयामि समस्तराजोपचार देवोपचार भक्त्योपचार शक्त्योपचार मंत्रोपचार तंत्रोपचार सर्वोपचार पूजाः समर्पयामि अनया पूजया श्रीमहागणाधिपतये नमः सुप्रीता सुप्रसन्ना वरदा भवतु श्रीमहागणाधिपति प्रसादं यजमानस्य शिरसा गृह्णातु सहस्रपरमा देवी शतमूला शताङ्कुर सर्वगुं मर्तु मे पापं दूर्वादुष्टनाशिनी सुमुखं महागणपति प्रसाद सिद्धिरस्तु गणपतिं यथास्थानं प्रवेशयामि We just completed Ganesh Puja and now we are doing Shuddhi Punyaha Vachana. So purify all the things here and ourselves. We are doing Punyaha Vachana, the Varuna Puja, means the Kalash Puja. Om Ma Kalashe Eshudhavati Pavitre Parishichyate Ukter Yagnesha Varthate Tatitriso Amarochana Rohanabhra Jasedevam Tirapavitramati Apo Dharyamatuguho Devena Savitrotputa Vaso Suryasya Rashmivihi Apo Vaidagam Sarvam Vishwa Bhutanyapa Pranavapo Pajavapo Namapo Amrutamapa Sambradapo Viradapo Saradapo Chandakshapo Jyotikshyapo Yogushyapa Satyamapa Sarva Devatapo Bhurбhuvassu Varapo Om Shivapasuntu Om Gandhaha Gandhadvaram Duradharisham
नित्यपुष्टाङ्गरीषणीम् ईश्वरीं सर्वभूतानां तामिहोपफुषे श्रियं सुगन्धाः पान्तु ॐ पुष्पाणि सुपुष्पाणि पान्तु ॐ सुमनसः सोमनस्यमस्तु ॐ अक्षतं चारिष्टं चास्तु ॐ अन्वाहार्यः सोमन्वाहार्योऽस्तु ॐ दक्षिणाः पान्तु बहुदेयं चास्तु विश्वे देवास्तक्तवा च पृथिमातर्मामायकं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यागं तु श्रोषेण्यां मनुष्येभ्यस्तं मा देवावन्तु शोभायै पितरो न वदन्तु मनः समाधीयतां समाहितमनतस्मः प्रसीदन्तु भवन्तः प्रसन्नाः स्मः रिपीट मम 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 ॐ शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु अचलमैश्वर्यमस्तु स्वस्ति शिवं कर्मास्तु कर्मसमृद्धिरस्तु पुत्राभिवृद्धिरस्तु गोत्राभिवृद्धिरस्तु गृहे धनधान्यसमृद्धिरस्तु पुनरपि गोब्राह्मणेभ्यः शुभं भवत् ऐशान्यां बहिर्देशे अरिष्टं निरसनमस्तु आग्नेयामित्पापं तत्प्रतिहतमस्तु यच्छ्रेयस्तदस्तु शुक्राङ्गारक बुध बृहस्पतिश्चर राहुकेतु सोमसहितादित्यपुरोगाः सर्वे ग्रहाः देवताः प्रियन्ताम् नैऋतिदेशे शाम्यन्तु घोराणि शाम्यन्तु पापाणि शाम्यन्तु ईतयः कलशेजुभानि वर्धन्तां जवार्तवस्तन्तु जवावोर्तयः सन्तु जवा वनस्पतयः सन्तु अहोरात्रे जवे स्यातामुत्तरे शुभकर्मग्नमस्तु सर्वाः सम्पदः सन्तु सर्वशोभनमस्तु महादेवः प्रियतां भगवान् नारायणः प्रियतां भगवान् नारायणः यत्पुण्यन्नक्षत्रं तत्पट्कुरवीता विशावयुदेति यदनक्षत्रनैति यावति तत्र सूर्यो गच्छेतु वरुणाय नमः ध्यायामि आवाहयामि सिंहासनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः स्थानं समर्पयामि स्थानान्तरे आचमनीयं समर्पयामि वरुणाय नमः वस्त्रोपवस्त्रार्थे अक्षतान् समर्पयामि वरुणाय नमः अलङ्करणार्थे दिव्यश्रीचन्दनं समर्पयामि ओं हा वरुणासनाय नमः ओं हा वरुणमूर्तये नमः वरुणाय नमः प्रचेतसे नमः स्वरूपिणे नमः पाम्पतये नमः तीर्थराजाय नमः मकरवाहनाय नमः जृम्बकाय नमः वाचास्ताय नमः पश्चिमाधिपतये जलाधिपतये श्रीवरुणाय नमः पूजां समर्पयामि वरुणाय नमः धूपमाघ्रापयामि वनस्पत्युद्भवेर्दिव्यैः नानाविधाग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि वरुणाय नमः दीपं दर्शयामि नैवेद्यं भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् वरुणाय नमः अमृतफलं निवेदयामि ॐ प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय समानाय स्वाहा ब्रह्मणे स्वाहा शुद्धाचमनीयं समर्पयामि वरुणाय नमः सकलाराधनेः स्वच्छितमस्तु वं वरुणाय नमः ॐ यत्सिद्धिते विशो यथा प्रदेवृणं व्रतं मुनीम सिद्ध्यविद्यवियत्किञ्चेदं वरुणदेव्ये जनेभिद्रोहमनुष्याश्चरामसि अचित्तीयत्तव धर्माजुयोऽपि ममानस्तस्मादेन सो देवरीरिषः कितवा सोयिद्रिरुपुन्नदीवी यद्वाघा सत्यमुतयन्न विद्मा सर्वात्ता विश्यसिधरेव देवाधाते स्यामवर्णप्रियासाः दधिक्रावन्नोकारशं जिष्णोरश्वस्य वाजनः सुरभिनो मुखाकरत् प्रण आयोगुं शितार्षत् आपोष्ठामय भुवस्तान ऊर्जे दधातना महेरणाय चक्षते यो विश्वतमोरदस्तस्य भार्य देहनः उषितिर्वमातरः तस्मारङ्गमामवो यस्य क्षयाय जन्मथा आपो जनयथा जनः हिरण्यवर्णः श्रियः पावकाय सुजातः कस्य भूयास्विन्द्रः अग्निया गर्भं दधिरे विरूपास्ताना पश्चगुस्योना भवन्तु या सागुं राजा वरुणो यातमध्ये सत्यान् ऋते वपश्यञ्जनानां मधुश्च यो याः पावकास्ताना पश्चगुस्योना भवन्तु यासान् देवादिवि गृह्णवन्ति पक्षया अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसो वन्दन्ति शुक्रास्ताना पश्चगुस्योना भवन्तु शिवे नमः चक्षुषा पश्यता पश्वया तनुभोपस्पृतजं मे सर्वागुम् अग्नेगुं रप्सुषदो हवे वोमयवच्छोपलमोजो निदत्तात् वरुणाय नमः यथास्थानं प्रवेशयामि
वरुणाय नमः यथास्थानं प्रवेशयामि ॐ प्राच्यां दिशि देवार्तिजो मार्जयन्तां दक्षिणायां दिशि माता पितरो मार्जयन्तां प्रतीच्यां दिशमतो मार्जयन्तां उदीच्यां दिश्या वनस्पतिरो मार्जयन्ताम् ऊर्ध्वाया संवत्सरो यज्ञपितरमार्जयन्ताम् अधोधराधरैर्नागेभ्यो मार्जयन्ताम् अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः Now the Kanya Agamana. She will come right now. Yeah, 11:20, right? धाता धातॄणां भुवनस्य स्पतिर्देवगुं सवितारमभिमादशाहम् Ladies and gentlemen, direct your attention to the back door for the entrance of your bridesmaids, ring bearer, and flower girl. The one we are using, right? August to what you sent. That's it, right? Not there. Pink one is Jayamala. Pink one is Jayamala, right? No, Jayamala is red one. It's the- Red one. it's the dark one. Ladies and gentlemen, a round of applause for your bridal party, ring bearer, and flower girls.
And now, ladies and gentlemen, please rise for the entrance of your bride. Once again, ladies and gentlemen, a round of applause for your bride this morning. ॐ ध्रुवन्ते राजा वरुणो रुद्रवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निष्टराष्ट्रं धारयतां ध्रुवम्. Now the parents' dakshina. In the Kerala tradition, we offer the dakshina to the parents. We will start the wedding. Om Yah Palanirya Phalapshpaya Shupushpunih Bruhaspati Prasutastano Munchantva Gumhasaha Phalam Manoratha Phalam Putra Pautra Pravardhanam Yasmat Tasmat Chivam Eshyat Ataha Shantim Prayachame. जी ऊपर आइए. ओम याः परिणीर्या फलापुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वा गुंहासाः फलं मनोरथ फलसिद्धिरस्तु. You want one more? Two. याः फलनिर्या फलापुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्तु. Give another one too. फलं मनोरथ फलसिद्धिरस्तु. अयं मुहूर्तः शुभमुहूर्त अस्तु. Now the Jaimala exchange of garlands. Yeah. Vastram. Just to go around. Both of you, right? Yeah. Okay. Yeah.
One more. याः फलनिर्यापलापुष्पाया च पुष्पणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वा गुंहासाः याः फलनिर्यापलापुष्पाया च पुष्पणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वा गुंहसः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनम् यस्मात् तस्मात् शिवम् एष्यात् अतः शान्तिं प्रयच्छ मे फलदानसम्पूर्णसकलफलावाप्तिरस्तु याः फलनिर्यापलापुष्पायाश्च पुष्पणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वा गुंहासः फलं मनोरथफलसिद्धिरस्तु After Jayamala, you can sit there. Okay. So stay still. Yeah. Yep. You both give to him. Okay. They both give to her. Okay. Give it to her. Okay. Hold. हाथ में पकड़ो. ये ले वो. Yeah. Please. Wait. Come back. Utiram. Om Pushpavati Prasuvati Phalanirap. You are first. She need to wear. Yeah. She need to wear first. Yep. याः फलनिर्यापलापुष्पायाश्च पुष्पणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वा गुंहसः फलं मनोरथफलसिद्धिरस्तु पुष्पावती प्रसूवती फलनिरफलावुता अश्वा इव सजत्वरीर् वीरधः पार इष्णवः. Yes. Yeah. Oh yes. Yeah. Again. Yeah. Again take. Yeah. Yeah. Again. Phalam. So again they will exchange their malas. Yeah. Yeah. Palaniryaapalapushpaya च पुष्पणीः Om बृहस्पते अतियदर्योभ्यः अयं मुहूर्तः शुभमुहूर्तः अस्तु. Sit done that or here because you need to do offer the fire. Sit here. Yep. You need to come closer. Yeah, please. Now the Mangal Phera, we are lighting the sacred fire before the Sumuhurta. Om ya Phalaniryaapalapushpaya pushpunihi Bruhaspati Prasuta Stano Muncantva Gumhataha Phalam Manoratha Phalam Putrapautra Pravarthanam Yasmat Tasmat Chivam Eshyat Ataha Shantim Prayachha Me Om Dhruvante Raja Varunor Dhruvandeva Bruhaspatihi Dhruvanta Indrashtagnishta
राष्ट्रं धारयितान् ध्रुवं पर्वत इवाविचाचलिः इन्द्रैवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभितिष्ठवृतन्यतः अधरे सन्तु शत्रवः इन्द्रैवृत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन् इन्द्रयेन मदीधरत् Show your hands. याः फलनिर्याभ्यः दितेन मन्यस्व नुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितः प्रसुवाहुमान्ते विघ्नेश्वराभ्यां नमः पूर्वादिदिक्षुन्द्राय नमः अग्नये नमः यमाय नमः निरुतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः इत्यभ्यर्च्य फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं तस्मात् शिवम् एष्यात् अतः शान्तिं प्रयच्छ मे फलदानसम्पूर्ण सकलफलावाप्तिरस्तु फलं मनोरथफलसिद्धिरस्तु द्वै ब्रह्मचारणप्राणमत्यप्रक्ष्यः मूर्धा देव्यपतिष्यत् अहमुताचार्यश्रेयान् भविष्यामि Do you have any brother here? Brother? His name, I can call him. Vinesh, we need you. द्वै ब्रह्मचारणप्राणमत्यप्रक्ष्यः मूर्धा देव्यपतिष्यतः मुदाचार्यश्रेयान् भविष्यामि यो मा सावित्रे समवादिष्टेति तस्मात् सावित्रे न संवदेत Can you come here once? Yeah. Ma, can you give the speeder here? Come sit here once. Oririshomaparadah enas sapatnapate bhavantvindranibhyam avabadhamahetaन् vasavordraditya prishprasham ogranchettaravadhyajamakrन् सर्वाञ्छमिन्द्रमुतो हवामहे योगो जेद्धनजिदश्वजिद्याः इमन्नो यज्ञं विहवेजुषस्वास्य कुर्मो हरिवो मेदिनन्तवा देवीं वाचमयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेषु मूर्जन्दुहाना धेनुर्वागस्मान् उपसुष्टुतैतु यद्वै ब्रह्मचारिणः. Someone distribute the flower petals for the Mangal Feras? No, they want to do it. Yeah. Come here. Can you stand up? द्वै ब्रह्मचारणप्राणमत्यप्रक्ष्यः
offer to her hand. Okay. Om Agnayebhyah Agnaye Swaha Somaya Swaha Agni Somabhyag Swaha Javatabhyam Idam Namama. Make sure you are not putting it inside the fire, okay? Make sure you are not putting inside the fire, okay? So now the Mangal Fira, walking around the holy sacred fire ceremony. They'll do it like 4 times. 3 times Ketan will go first, and the 4th time Vanessa will go the first. So 4 times they will do the Pradakshana. You do her half and you do him half. Half up. Om Ham Agnaye Swaha. And Lisa, touch his hand. Dravante Raja Varunar. Make sure you 4 times, okay? Dravante Raja Varunar. Dravandeva Bruhaspatihi. Dravanta Indra Sagnishta. Pelu pelu mangadiyo vartaya re pele mangal kayo nadan dehaya re madhva Half up, I can give half up. Om Ham Agnaye Swaha. Dhruvante Raja Varunar. Dhruvandeva Bruhaspatihi. Dhruvanta Indrashtagnishta. Rashtrandharayata Dhruvam. रूपाना दान देवाय रे सोने हइये आज Hare Swaha. Agnaye Swaha. 3rd time. Swaha. So each step, one is Dharma, Artha, Kama. Okay? So now the Kama. Om Dhruvante Raja Varunar. Dhruvandeva Bruhaspatihi. Dhruvanta Indrashtagnishta. Rashtrandharayatan Dhruvam. Parvata Iva Vichachalihi. Indraiveha Dhruvastishta. Go that side. Somaya Swaha. Somaya Swaha. Yep. Dhruvante Raja Varunar. Dhruvandeva Bruhaspatihi. Dhruvanta Indrashtagnishta. Rashtrandharayatan Dhruvam. Parvata Iva Vichachalihi. Indraiveha Dhruvastishta. Viharashtramudaraya. Avidishta Vrudanyataha. Adhare Santu Shatravaha. Indrayavrutraha Tishta. Apahakshetrani Sanjayanna. Indrayena Madidharat. Dhruvan Dhruvena Havisha. Tasmai Devadhibravanna.
ध्रुवन्ते राजा वरुणोर्ध्रुवं देवो बृहस्पतिः Hey, he will do it online, okay? No, he'll do it online, okay? ध्रुवन्ते राजा वरुणोर्ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् अयं शीघ्रमेव कल्याणप्राप्तिरस्तु अयं मुहूर्तः शुभमुहूर्तस्तु Can you give that one? The Saptapadi. नोरीरिषोमापराधाः येन सपत्नापते भवन्विन्द्राग्निभ्याम् अपबाधामहे तान् वसवोर्द्रादित्या उपरिस्पृशम् मोग्रं चेत्तारमधिराजमक्रन् सर्वाञ्छमिन्द्रममुतो हवामहे योगोजिद्ध न जिदश्वजिद्याः इमन्नो यज्ञं वेहवेजुषस्वास्य कुर्मो हरिवो मेदिनन्त्वा ध्रुवन्ते राजा वरुणोः ध्रुवं देवो बृहस्पतिः. Now the Saptapadi, the 7 steps, making their steps together for the first time. Dhruvantebhyah. Very decapitated. एकविषे विष्णुस्तान्वेत् Now you go that side. Both hold your hands. Come that side. Om एकविषे विष्णुस्तान्वेत्. No, right? With this finger. On the top, yeah. You also. Ekavise Vishnustanvet. Now the second one. Dve urdhve Vishnustanvet. Third one. Trini padani Vishnustanvet. Fourth one. Chattvarivo Vishnustanvet. पंचपशुभ्यो विष्णुस्तान्वेत् षड्ऋतुभ्यो विष्णुस्तान्वेत् सप्तहोताभ्यः. Now make a round and come here. ध्रुवन्ते राजा वरुणोर्ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयितान् ध्रुवं पर्वत इवाविचाचलिः इन्द्रैवेह ध्रुवस्तिष्ठा इह राष्ट्रमधारय अभितिष्ठभृतन्यतः अधरे सन्तु शत्रवः इन्द्रैवरुत्रः तिष्ठा अपः क्षेत्राणि सञ्जयन्नो इन्द्रयेण मदीधरतु अयं मुहूर्त शुभमुहूर्त अस्तु. Sit down, please.
द्वै ब्रह्मचारिणः. Now the Mangala Sutra Puja. Get the Mangala Sutra. Put it here. Not now. First we are doing the puja first. Put it here, Amma. Idhar se le. Put it here. This is the Kerala tradition. First we are doing the Mangala Gauri Puja. Gauri me maya salilani takshatyekapadi dvipadi sa chatushpadi ashtapadi navapadi babhuvashi. No, the smala is after tali, okay? Yeah. Varamala is after tali, yeah. Drvantebhyah Mangalya Gauri Devatabhyo Namaha. Mangalya Gauri Devatabhyo Namo Namaha. Mangalyadhisthana Devatabhyo Namaha. Drvante Raja. We'll do some puja. 12 bandane? 12, exact 12. 12 o'clock. गौरी माय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूषि सहस्राक्षरा परमे व्योमन् गणाम्बिकाय विद्महे महातपाय धीमहि तन्नो गौरीः प्रचोदयात्. मांगल्याधिष्ठान श्री महागौरी देवतायै नमो नमः. गौरी देवताभ्यो नमः. ध्रुवन्तेभ्यः ध्रुवन्ते राजा वरुणोर् ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च. Here, Ketan, hold this. Both have repeat. Sarvamangala Mangalye Shive Sarvartha Sadhake Sharanye त्रयंबके गौरी नारायणी नमोस्तुते. ओम श्री मांगल्य गौरी देवतायै नमः. ध्यायामि ध्यानं समर्पयामि. ध्यायामि ध्यानं समर्पयामि. आवाहयामि आसनं समर्पयामि. मांगल्य गौरी देवतायै नमो नमः. पादयोः पाद्यं समर्पयामि. हस्तयोः अर्घ्यं समर्पयामि. मुखे आचमनीयं समर्पयामि. मांगल्य गौरी देवतायै नमो नमः. शुद्धोदक स्नानं समर्पयामि. स्नानानन्तरे शुद्धाचमनीयं समर्पयामि. वस्त्र उपवस्त्रार्थे पुष्पाणि समर्पयामि. अलङ्करणार्थे दिव्यश्री चन्दन हरिद्रादि कुङ्कुमं समर्पयामि. मांगल्याधिष्ठान देवतायै नमः. गौरी माय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूषि सहस्राक्षरा परमे व्योमन्. मांगल्य गौरी देवतायै नमो नमः. गौरी माय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूषि सहस्राक्षरा परमे व्योमन्. गणाम्बिकाय विद्महे महातपाय धीमहि तन्नो गौरीः प्रचोदयात्. मांगल्याधिष्ठान देवतायै नमो नमः. Offer little kumkuma here, okay? मांगल्य गौरी देवतायै नमो नमः. नमस्तोपचारं समर्पयामि. नमस्तोपचारं समर्पयामि. द्वै ब्रह्मचारिण प्राणमत्य प्रक्ष्यः मूर्धा देवी अपतिष्यत्. ओम वनस्पत्युद्भवेभ्यः ओं प्रकृत्यै नमः. ओं विकृत्यै नमः. ओं विद्यायै नमः. ओं सर्वभूतप्रदाय नमः. ओं श्रद्धायै नमः. ओं विभूत्यै नमः. ओं सुरभ्ये नमः. वाच्यै नमः. ओं पद्मालयाय नमः. ओं पद्मायै नमः. ओं शुचये नमः. लिटिल बिट शुचये नमः. ओं स्वाहायै नमः. स्वधायै नमः. सुधायै नमः. धन्याय नमः. मृण्मये नमः. लक्ष्म्यै नमः. नित्यपुष्टाय नमः. विभावर्ये नमः. आदित्ये नमः. आदित्ये नमः. दीप्ताय नमः. वसुधाय नमः. वटुदारण्ये नमः. कमलाय नमः. कान्ताय नमः. कामाक्ष्यै नमः. क्रोधसम्भवाय नमः. अनुग्रहपराय नमः. बुद्धये नमः. अनघाय नमः. हरिवल्लभाय नमः. अशोकाय नमः. अमृताय नमः. दीप्ताय नमः. लोकशोकविनाशिन्ये नमः.
धर्मनिलयाय नमः करुणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ताय नमः पद्माक्षे नमः पद्मसुन्दर्ये नमः पद्मोद्भवाय नमः पद्ममुख्ये नमः पद्मनाभप्रियाय नमः रमायै नमः पद्ममालाधराय नमः देव्ये नमः पद्मिन्ये नमः पद्मगन्धिन्ये नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रसादामुख्ये नमः प्रभाय नमः चन्द्रवदनाय नमः चन्द्राय नमः चन्द्रसहोदर्ये नमः चतुर्भुजाय नमः चन्द्ररूपाय नमः इन्दिराय नमः इन्दुशीतलाय नमः आह्लादरण्ये नमः पुष्ट्ये नमः शिवाय नमः शिवकर्ये नमः सत्ये नमः विमलाय नमः विश्वनन्ये नमः तुष्टये नमः दारिद्र्यनाशिन्ये नमः प्रीतिपुष्करण्ये नमः शान्ताय नमः शुक्लमाल्यामराय नमः श्रीयै नमः भास्कर्ये नमः विरुणलयाय नमः वरारोहाय नमः यशस्विन्ये नमः वसुन्धराय नमः उदाराङ्गाय नमः हिरण्ये नमः हेममालिन्ये नमः धनधान्यकर्ये नमः सिद्धये नमः स्त्रेण सौम्याय नमः रूपप्रदाय नमः रूपवेश्मगतानन्दाय नमः वरलक्ष्म्ये नमः सुप्रदाय नमः शुभाय नमः हिरण्यप्राकाराय नमः समुद्रतनयाय नमः जयायै नमः मंगलायै नमो नमः मांगल्याधिष्ठानदेवताय नमः पूजां समर्पयामि वनस्पत्युद्भवैर्दिव्यैः नानागन्धैः सुसंयुतः अग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यता मांगल्य गौरीदेवतायै नमो नमः सुगन्धं धूपमाघ्रापयामि साक्षात् प्रत्यक्षमङ्गलदीपं दर्शयामि आचमनीयं समर्पयामि नैवेद्यं भूर्भुवस्सुवः माङ्गल्यगौरीदेवतायै नमो नमः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अमृतफलं निवेदयामि माङ्गल्यगौरीदेवताभ्यो नमः प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा तमानाय स्वाहा ब्रह्मणे स्वाहा माङ्गल्यगौरीदेवतायै नमो नमः चूतफलं निवेदयामि ताम्बूलं समर्पयामि माङ्गल्यगौरीदेवतायै नमो नमः गौरीं माय सलिलाणि तक्षत्यैकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवशी सहस्राक्षरा परमे व्योमन्नगणाम्बिकाय विद्महे महातपाय धीमहि तन्नो गौरीः प्रचोदयात् माङ्गल्याधिष्ठानदेवतायै नमः ॐ गणाम्बिकाय विद्महे महातपाय धीमहि तन्नो गौरीः प्रचोदयात् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तु ते माङ्गल्यगौरीदेवतायै नमो नमः आनन्दकर्पूरमङ्गलदिव्य शो लाइक दिस माङ्गल्याधिष्ठानदेवतायै नमो नमः नीराजनं दर्शयामि आचमनीयं समर्पयामि दोनों हाथ से ले वो आरती ठीक आरती हाँ ॐ सर्वाभ्यो नमः यद्वै ब्रह्मचारिण प्राणमत्यप्रक्ष्यः रिपीट माङ्गल्य गौरी देवतायै नमः ताम्बूलादि समस्त उपचार पूजां समर्पयामि ताम्बूलादमस्तोपचारान् समर्पयामि गौरीं माय सलिलाणि तक्षत्यैकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूषी सहस्राक्षरा परमे व्योमन् I know who is all our wedding done, right? Then touch, you can touch here, please. Yeah. गौरीं माय सलिलाणि तक्षत्यैकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवशी सहस्राक्षरा परमे व्योमन् Just give it to him so that they will show. Please all of you bless the Mangalya Sutra. Sound please. You also you sit down. You stand up. Just show it. Show it.
ध्रुवन्ते राजा वरुणोर्ध्रुवं देवो बृहस्पतिः सुलग्ने सावधानाः सुमुहूर्ते सावधानाः श्रीलक्ष्मीनारायणस्य सावधानाः लक्ष्मी संयुतविग्रहोऽपि च हरिब्रह्मा जगत्कारणो देवेशो हुतवाहनः पितुपतिर्दैत्येश्वरः कोनपः वारीशः पवनश्च किन्नरपतिरुद्रोऽपि दिक्पालकाः श्रीलक्ष्मीनारायणयोर्विवाह कुर्वन्तु वां मङ्गलम् सुलग्ने सावधानाः सुमुहूर्ते सावधानाः श्रीलक्ष्मीनारायणस्य सावधानाः लक्ष्मी जगत्रुपैकजुपदा भविष्यति भारती छाया सूर्यवधू पुलोमतनया स्वाहा स्वधारुन्धति देवी वारुणकन्यका वणिसुता हल्यानसूयावती श्रीविवाहसमये कुर्वन्तु वां मङ्गलम् सुलग्ने सावधानाः सुमुहूर्ते सावधानाः श्रीलक्ष्मीनारायणस्य सावधानाः विश्वामित्रवसिष्ठगौतमशुकव्यासाङ्गिरो भार्गवाः भारद्वाजमरीचकण्डपुलः पौलस्त्यकुम्भोद्भवौ मार्कण्डेयविभण्डनारदमुखा देवर्षियोगीश्वराः श्रीमहाविष्णयोर्विवाहसमये कुर्यात् सदा मङ्गलम् सुलग्ने सावधानाः सुमुहूर्ते सावधानाः श्रीलक्ष्मीनारायणस्य सावधानाः श्रीरामेश्वरचोक्कनाथविदितौ श्रीकुम्भकोणेश्वरः केदारेश्वरमहाबलेश्वर शिवौ श्रीशैलमल्लेश्वरः मायूरेश्वरवृद्धशैलनिलयो ब्रह्मेशमुक्तीश्वराः श्रीमहाविष्णयोर्विवाहसमये कुर्वन्तु वां मङ्गलम् सुलग्ने सावधानाः सुमुहूर्ते सावधानाः श्रीलक्ष्मीनारायणस्य सावधानाः भूतेशः परमेश्वरः पशुपतिर्भृत्यः पुरश्चङ्करः कारुण्यैकविधिः कलानिधिकलः कालाङ्गिलो गौतभिः वामाङ्गे हिमवद्गिरीश्वरसुतां गङ्गां कपर्दीं सुतां कल्याणोत्सवतत्परस्थ भवतां कुर्यात् सदा मङ्गलम् सुलग्ने सावधानाः सुमुहूर्ते सावधानाः श्रीलक्ष्मीनारायणस्य सावधानाः ईशार्धाङ्गपिनाकिनी पशुपतेरानन्दसंवर्धिनी कल्याणी गिरिनायकप्रियसुता गौरी शिवप्रियः मार्कण्डेयकात्यायनी मनसदा पाठानिरा पार्वती कल्याणोत्सवतत्परस्थ भवतां कुर्यात् सदा मङ्गलम् सुलग्ने सावधानाः सुमुहूर्ते सावधानाः श्रीलक्ष्मीनारायणस्य सावधानाः रत्नालङ्कृतहेमनिर्मितलसत्कल्याणसंवर्धिनी कैलासार्जुतरार्जरार्जितवपुर्नन्दीशनन्दीश्वरो वीणाविशारदः पशुपतिर्गम्भीरकण्ठस्वनः कल्याणोत्सवतत्परस्थ भवतां कुर्यात् सदा मङ्गलम् सुलग्ने सावधानाः सुमुहूर्ते सावधानाः श्रीलक्ष्मीनारायणस्य सावधानाः गट्टिमेलं प्लीज गट्टिमेलं ओम मांगल्यं तन्तु नानेन तव जीवन हेतुना कंठे बध्नामि शुभगे भक्तानां मंगलं कुरु मांगल्यं तन्तु नानेन लोक तव जीवन हेतुना कंठे बध्नामि शुभगे त्वं जीव शरदश्यतौ मांगल्यं तन्तु नानेन
स्वजीवन हेतुना कंठे take kumkuma, apply on the knots. थोड़ा सा very reduce. मांगल्यं तन्तुनानेन तव जीवन हेतुना कंठे बध्नामि शुभगे. Now the Varamala, the garlands exchanging. Om Pushpavate Prasuvate Phalinera Phalavuta Ashvayava Sajitvarer Veradha Parayishnavaha Dhruvante Raja Varunor Dhruvandevo Bruhaspatehi Dhruvanta Indrashtagnishta Rashtandharayatan Dhruvam. Now the Swarnamala exchange and the ring exchange. Yeah. Om Dhruvante Raja Varunor Dhruvandeva Bruhaspatehi Dhruvanta Indrashtagnishta Rashtandharayatan Dhruvam Parvata Iva Vichachalihi Indraiveha Dhruvasthishtha Iha Rashtramudharaya Abhitishta Vratanyataha Adhare Santu Shatravaha Dhruvante Raja Varunor Dhruvan. You need to take the hat. Take it, yeah. Huh? Is it locked? Dhruvante Raja Varunor Dhruvandevo Bruhaspatehi Dhruvanta Indrashtagnishta Rashtandharayatan Dhruvam Parvata Iva Vichachalihi. Now the Pudava presentation. Pudava. Now the Ketan gives new clothes to Vanessa, symbolizing the start of the new life. Om ya phalanirya phala pushpaya cha pushpuni phalam manoratha phala siddhirastu. Hold and do the pradakshina. Okay? Yeah. Both. You also follow her. Only one? Dhruvante Raja Varunor Dhruvandevo Bruhaspatihi. Sindur Dharan. Yeah. Now the Sindhur symbolizes that she is married. From here to top. Dhruvante Raja Varunor Dhruvandevo Bruhaspatihi Dhruvanta Indrashtagnishta Rashtandharayatan Dhruvam. Ayam Muhurta Shubha Muhurta Astu Sumuhurta Kale Suryadinam Navanam Grahanam Atyantanukulya Shubha Phala Siddhirastu. Ayam Muhurta Shubha Muhurta Astu Sumuhurta Kale Ebhyaha. See? So now the happy time. Now the Kansar Bhakshan. Now the Kansar Bhakshan. Ready here? Kansar Bhakshan and then Kanyadan, right? Okay. Now the Kanyadana. You both come here. Okay. You sit down first. Sit down. They're washing the feet, right? They'll wash the feet. No washing. No, I know. But before that, no washing. Remove. Yeah.
ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ಸ್ವರೂಪಾಯ ವರಾಯ ವರಾಯ ಇದಂತೇಭ್ಯಃ நான் கொடுத்துறேன், நீங்கள் வாங்க, கொஞ்சம் முன்னாடி வாங்க, நான் கொடுத்துறேன். வெத்தலை, கொக்கோனட்டு, பழம். ஓகே, நீங்கள் கூட வாங்கம்மாங்க, அவர் பக்கத்தில் வாங்க. Give to her. Anisa, you hold. Your father will hold your hands and offer to him. Okay? ஆமாம், நீங்கள் பிடிச்சிக்கோங்க, அவர் கையை பிடிச்சிக்கோங்க. ஓகே, ஒரே நிமிஷம் அப்படியே வச்சுக்கோங்க. ஓகே அம்மா, நீங்கள் அந்த கொக்கோனட்டு மேலே அந்த கொஞ்சமாக ஜலம் போட்டுங்க, ஒரு வாட்டர். ஸோ ஆஸ்கிங், ஆஃபரிங் ஹர் டாட்டர் அண்ட் ஆஸ்கிங், आस्क हिम. ओके, धर्मे च, रिपीट करो, अर्धे च कामे च त्वयैषा ना अति चरि तव्याः. Anything comes in the life, dharme cha, ardhe cha, kame cha, in all the steps you are not leaving my daughter. If you promise, then I'll do the Kanyadana. He's asking you. Of course. Repeat. Na aticharami. So I'm promising you. Okay? Dhruvante raja varunor dhruvan deva bruhaspatihi dhruvanta indrashtagnishta. Now you remove it. Dhruvanta indrashtagnishta राष्ट्रं धारयतां ध्रुवम्. ध्रुवं देवो बृहस्पतिः कन्यादानमुहूर्तः. आप दोनों ले वो, आप दोनों ले वो. Give it to him, Mama. कन्यादान मुहूर्त शुभ मुहूर्त अस्तु. Hello, she's all yours. Huh? Yeah. Okay. Here. You want the coconut too? कन्यादान मुहूर्त शुभ मुहूर्त स्थिति भवन्त महान्तो न गृह्णन्तु. कन्यादान मुहूर्त शुभ मुहूर्त अस्तु. ध्रुवन्तेभ्यः. प्रदक्षिण. ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्. यद्वै ब्रह्मचारः यद्वै ब्रह्मचारिणः प्राणमत्यप्रक्ष्यः मूर्धा देव्यपतिष्यत्. Sit down once, okay. Sit down. See.
If you wear this one, then just simply try. No, you need to show. Mama? Mom? Yes, sister. They simply put, you can, they will remove it again. ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रष्टाग्निष्टराष्ट्रन्ध रयितान् ध्रुवम् अयं मुहूर्त शुभमुहूर्तोऽस्तु. No, no. It's okay. And with that, do one pradakshina and sit down, okay? Hold her hand, do one pradakshina and sit down, Kansar Bhakshan, okay? That's it. Only one around the fire. Okay? Time 12:15. Kansar Bhakshan. Yep, yep. I'll do 3. One second. ध्रुवन्ते राजा वरुणोर्ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रष्टाग्निश्च राष्ट्रं धारयितान् ध्रुवं पर्वत इवाविचाचलिः इन्द्रैवेह ध्रुवस्तिष्ठ इह राष्ट्रमुधारय अभितिष्ठभृतान्यताः. संसार भक्षण. Ema? Look, she. Sarbot? Mangama. Renishama. You need to pull hers. I'll tell you. And yeah. Yeah, just feed them, feed to each other. No, you need to feed. The greatness of India, we have a lot of traditions in each and every part. Huh? He is asking you gifts. He is asking you some gift. More sweets, more gifts. Huh? Look, give the cup. Dhruvante raja varunor dhruvan devo bruhaspatihi. लाखे माही घी केरी धार कंसार के वो गण्यो लागे सासू जी शुभ सजी शणगार
પીરસવાને આવી રે જીની વાતી સાકર તૈયાર ધરી ભરીને લાવી રે લાડો લાડી જમે રે કંસાર અખંડ સૌભાગ્યવતી. કેવો All ગણ્યો the લાગે રે 7, 5 or 11, whatever you want. Ready? Yeah, please. And Venisa's mother is blessing her and offering her the lamp, like some tradition like Kerala. No, sit down and take it, please. Put some kumkumama wherever she wants on the hand or wherever she wants. No, actually here, but that's why I'm asking you. Just put it here. That's why. If you ask Panditji, he will put here. Okay? Yeah. Dhruvande Raja Varunor Dhruvandevo Bruhaspatihi. First, bless her after the gift. Okay. Yeah. Now tell in her ear, Akhanda Saubhagyavati. Put the hand here on her head and tell in her ear, mein, Akhanda Saubhagyavati. It's coming right. All 5 at a time. Please, all the ladies come for the Akhanda Saubhagyavati. You need some help? You want me to put here? This one? Okay. Yeah. તને સાચવે પાર્વતી અખંડ સૌભાગ્યવતી તને સાચવે પાર્વતી અખંડ સૌભાગ્યવતી તને સાચવે सीता सती अखंड सौभाग्यवती माना खोरा समूह आंगणों ते मुख्यों बाप नामन समाबारणों ते तजो तो कार का घरनी थती अखंड सौभाग्यवती भगवान ने आजे भणावी दीधी भगवान ने आजे भणावी दीधी विश्वास કરીને ભણાવી દીધી તારો સાચો સગો છે પતિ અખંડ સૌભાગ્યવતી તને સાચવે પાર્વતી અખંડ સૌભાગ્યવતી માના ખોરા સમૂહ આંગણો તે મુખ્યો બાપ નામન સમાબારણો તે તજો તો કાર કા ઘરની થતી અખંડ સૌભાગ્યવતી Ashirwad. Just they will announce, right? After them they will announce. ભગવાન ને આજે ભણાવી Now the Ashirwad. દીધી ભગવાન Ashirwad and the announcement. Yes.
Yeah, okay. You want to announce first? You want this? You want this? Okay. Yeah. Now the Ketan and Vanessa Patel walking out. Guinea Labs. Ladies and gentlemen, one more time, a round of applause for your newlyweds.